जय श्रीकृष्ण श्रीकृष्णकर्णामृतं द्वितीयश्वासः अभिनवनवनीता स्निग्धमापीतदुग्धं दधिकणपरिदिग्धं मुग्धमङ्गं मुरारेः दिशतु भुवनकृच्छ्रच्छेदी तापिञ्चगुच्छच्चवी नवसिखिपिञ्चालाञ्छितं वाञ्छितं नः यां दृष्ट्वा यमुनां पिपासुरनिशं यूहो गवां गाहते विद्युद्वानिति नीलकण्ठनिवहो यां दृष्टमुत्कण्ठते उत्तंसायतमालपल्लवमिति छिन्दन्ति यां गोपिकाः कान्तिः कालयशासनस्य वपुषः सा पावनी पातु नः देवः पायात् पयसि विमले या मुने मज्जतीनां याचन्तीनामनुनयपदैः वञ्चितान्यं शुकानि लज्जोलोलैरलसविलसैः उन्मिषत्पञ्चबाणैः गोपस्त्रीणां नयनकुसुमैः अर्चितः केशवो नः मातर्नतः परमनुचितं यत्कलानां पुरस्तात् अस्ताशङ्खं झटरपिटरी पूर्तये नर्तितासि तक्षन्तव्यं सहजसरले वत्सले वाणि कुर्यां प्रायश्चित्तं गुणगणनया गोपवेशस्य विष्णोः अङ्गुल्यग्रैः अरुणकिरणैः मुक्तसमृद्धरन्ध्रं वारं वारं वदनमरुता वेणुमापूरयन्तं व्यत्यस्थाङ्घ्रिं विकचकमला छायविस्तारनेत्रं वन्दे वृन्दावनसुचरितं नन्दगोपालसूनं मन्दं मन्दं मधुरनिनदैः वेणुमापूरयन्तं वृन्दं वृन्दावनभुवि गवां चारयन्तं चरन्तं चिन्धोभागे शतमखमुखा ध्वंसनीनां दानवानां हन्तारं तं कथय रसने गोपकन्या भुजङ्गं वेणीमूले विरचितघनश्यामपिञ्चावचूडो विद्युल्लेखावलयित इव स्निग्धपीताम्बरेण मामालिङ्घन्मरकतमणिस्तं